సరళ భాష సంస్కృతం సరస భాష సంస్కృతం సరస సరళ మనోజ్ఞ మంగళ దేవ భాష సంస్కృతం మధుర భాష సంస్కృతం మృదుల భాష సంస్కృతం మృదుల మధుర మనోహరామృత తుల్య భాష సంస్కృతం దేవ భాష సంస్కృతం వేద భాష సంస్కృతం భేద భావ వినాశకం ఖలు దివ్య భాష సంస్కృతం పరిలసిత కావ్య మనోజ్ఞ భాష సంస్కృతం శాస్త్ర భాష సంస్కృతం శాస్త్ర భాష సంస్కృతం శాస్త్ర శాస్త్ర ప్రదర్శ భారత రాష్ట్ర భాష సంస్కృతం ఓం నమో వెంకటేశాయ. సంస్కృతం నేర్చుకుందాం కార్యక్రమానికి స్వాగతం. ఓం నమో వెంకటేశాయ. సంస్కృత్ మాతృభాష నహీ హై. సంస్కృత్ 5000 వర్షోం కీ మహోన్నత భారతీయ సభ్యతా కా प्रतिनिधित्व करती है. इस भाषा को सीखने से शुद्ध उच्चारण, स्पष्ट भावाभिव्यक्ति, ज्ञान और विज्ञान प्राप्त होते हैं. एक सामान्य मानव को महोन्नत बनाने के लिए अपेक्षित सामग्री और शक्ति संस्कृत वाङ्मय में विद्यमान है. तिरुपति में स्थित हमारा राष्ट्रीय संस्कृत विद्यापीठ संस्कृत भारती के सहयोग से तिरुमल तिरुपति देवस्थानों की श्री वेंकटेश्वर भक्ति चैनल की सहायता से संस्कृत सीखेंगे इस कार्यक्रम को चला रहा है. इस कार्यक्रम के द्वारा हम आपको संपूर्ण संस्कृत सिखाएंगे ऐसा दावा नहीं करते हैं, परंतु हम आपको सुगम द्वार के द्वारा संस्कृत भाषा भवन में प्रवेश कराना चाहते हैं. तो आइए संस्कृत सीखेंगे इस कार्यक्रम में आपका हार्दिक स्वागत करते हैं. ओम नमो वेंकटेशाय. पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् గత భాగంలో నేర్చుకున్న కొన్ని ముఖ్యాంశాలను ఇప్పుడు పునఃసమీక్షించుకుందాం. ఏకహ దంతకూర్చహ
దంతకూర్చద్వయం దంతకూర్చద్వయం త్రయః దంతకూర్చాః సంతి త్రయః దంతకూర్చాః సంతి త్రయః విద్యుత్కోశాః సంతి త్రయః విద్యుత్కోశాః సంతి త్రయః చమసాః సంతి త్రయః చమసాః సంతి గత భాగంలో నేర్చుకున్న పాఠాన్ని పునఃసమీక్షించుకున్నాం కదా నలుగురు నాలుగు అనడానికి పురుషులను స్త్రీలను నలుగురు అనడానికి ఎలా సంబోధించాలో నేర్చుకుందాం నమో నమః నమో నమః మహోదయ నమో నమః నమో నమః మహోదయ పఠామః ఆం ఏకః బాలకః అస్తి బాలకద్వయం అస్తి త్రయః బాలకాః సంతి త్రయః బాలకాః సంతి చత్వారః బాలకాః సంతి చత్వారః బాలకాః సంతి ఏకా బాలికా అస్తి బాలికాద్వయం అస్తి బాలికాద్వయం అస్తి తిస్రః బాలికాః సంతి తిస్రః బాలికాః సంతి చతస్రః బాలికాః సంతి చతస్రః బాలికాః సంతి ఏకం కంకతం అస్తి కంకతద్వయం అస్తి త్రీణి కంకతాని సంతి త్రీణి కంకతాని సంతి చత్వారి కంకతాని సంతి చత్వారి కంకతాని సంతి చత్వారి కంకతాని సంతి చత్వారః దంతకూర్చాః సంతి చత్వారః దంతకూర్చాః సంతి చతస్రః నిర్యాసపట్టికాః సంతి చతస్రః నిర్యాసపట్టికాః సంతి చతస్రః నఖరంజన్యః సంతి చతస్రః నఖరంజన్యః సంతి చత్వారి పుస్తకాని సంతి చత్వారి పుస్తకాని సంతి చత్వారః చతస్రః చత్వారి చత్వారః చతస్రః చత్వారి చత్వారః చతస్రః చత్వారి చత్వారః బాలకాః పఠంతి చతస్రః బాలికాః పఠంతి చత్వారి వాహనాని ఆగచ్చంతి చత్వారః బాలకాః పఠంతి చతస్రః బాలికాః పఠంతి చత్వారి వాహనాని ఆగచ్చంతి చత్వారః బాలకాః పఠంతి చత్వారః బాలకాః పఠంతి చతస్రః బాలికాః పఠంతి చత్వారి వాహనాని ఆగచ్చంతి చత్వారః పురుషాః విద్యాలయం గచ్చంతి చత్వారః పురుషాః విద్యాలయం గచ్చంతి చతస్రః బాలికాః పాఠం పఠంతి చతస్రః బాలికాః పాఠం పఠంతి చతస్రః బాలికాః పాఠం పఠంతి చతస్రః బాలికాః పాఠం పఠంతి చత్వారః శిలాఖండాః సంతి చతస్రః సమ్మార్జన్యః సంతి చత్వారి పుష్పాణి సంతి
चत्वारः शिलाखण्डाः सन्ति चतस्रः सम्मार्जन्यः सन्ति चत्वारि पुष्पाणि सन्ति चत्वारः शिलाखण्डाः सन्ति चतस्रः सम्मार्जन्यः सन्ति चत्वारि पुष्पाणि सन्ति अहं शब्दं वदामि भवन्तः चत्वारः चतस्रः चत्वारि इति योजयित्वा वाक्यं वदन्तु अस्तु आम् अभ्यासं कुर्मः आम् बालकाः पठन्ति चत्वारः बालकाः पठन्ति चत्वारः बालकाः पठन्ति वानराः क्रीडन्ति चत्वारः वानराः क्रीडन्ति चत्वारः वानराः क्रीडन्ति शिलाखण्डाः सन्ति चत्वारः शिलाखण्डाः सन्ति चत्वारः शिलाखण्डाः सन्ति वृक्षाः सन्ति चत्वारः वृक्षाः सन्ति वृक्षाः वने सन्ति चत्वारः वृक्षाः वने सन्ति चमसाः गृहे सन्ति चत्वारः चमसाः गृहे सन्ति चमसाः चषके सन्ति चत्वारः चमसाः चषके सन्ति स्यूताः सन्ति चत्वारः स्यूताः सन्ति विद्यालयाः सन्ति चत्वारः विद्यालयाः सन्ति बालिकाः विद्यालयं गच्छन्ति चतस्रः बालिकाः विद्यालयं गच्छन्ति पेटिकाः सन्ति चतस्रः पेटिकाः सन्ति मापिकाः सन्ति चतस्रः मापिकाः सन्ति लेखन्यः सन्ति चतस्रः लेखन्यः सन्ति अङ्कन्यः सन्ति चतस्रः अङ्कन्यः सन्ति निर्यासपट्टिकाः सन्ति चतस्रः निर्यासपट्टिकाः सन्ति नर्तक्यः नर्तनं कुर्वन्ति चतस्रः नर्तक्यः नर्तनं कुर्वन्ति गायिकाः गीतं गायन्ति चतस्रः गायिकाः गीतं गायन्ति चतस्रः गायिकाः गीतं गायन्ति कर्तर्यः सन्ति चतस्रः कर्तर्यः सन्ति चतस्रः कर्तर्यः सन्ति अङ्गुल्यः सन्ति चतस्रः अङ्गुल्यः सन्ति चतस्रः अङ्गुल्यः सन्ति फलानि पतन्ति चत्वारि फलानि पतन्ति पुस्तकानि सन्ति चत्वारि पुस्तकानि सन्ति चत्वारि पुस्तकानि सन्ति युतकानि सन्ति चत्वारि युतकानि सन्ति ऊरुकाणि सन्ति चत्वारि ऊरुकाणि सन्ति भवनानि सन्ति चत्वारि भवनानि सन्ति गृहाणि सन्ति चत्वारि गृहाणि सन्ति क्रीडनकानि सन्ति चत्वारि क्रीडनकानि सन्ति व्यजनानि सन्ति चत्वारि व्यजनानि सन्ति पुष्पाणि सन्ति
चत्वारि पुष्पाणि सन्ति पुष्पाणि सन्ति चत्वारि पुष्पाणि सन्ति उत्तमम् सुब्रह्मण्य वृक्षः अस्ति वृक्षः अस्ति वृक्षे चत्वारः पिकाः सन्ति वृक्षे चत्वारः पिकाः सन्ति वृक्षे चतस्रः शाखाः सन्ति वृक्षे चतस्रः शाखाः सन्ति वृक्षे चत्वारि फलानि सन्ति वृक्षे चत्वारि फलानि सन्ति उत्तमम् कण्वा दशरथस्य चत्वारः पुत्राः आसन् दशरथस्य चत्वारः पुत्राः आसन् चतस्रः शाटिकाः सन्ति चतस्रः शाटिकाः सन्ति चत्वारि विमानयानानि आगच्छन्ति चत्वारि विमानयानानि आगच्छन्ति समीचीनम् साई विजय वने चत्वारः व्याघ्राः सन्ति वने चत्वारः व्याघ्राः सन्ति क्रीडाङ्गणे चतस्रः बालिकाः क्रीडन्ति क्रीडाङ्गणे चतस्रः बालिकाः क्रीडन्ति मम गृहे चत्वारि वाहनानि सन्ति मम गृहे चत्वारि वाहनानि सन्ति समीचीनं गुरुराजा राजयोगः ज्ञानयोगः भक्तियोगः कर्मयोगः इति चत्वारः योगाः सन्ति चतस्रः बालिकाः उद्याने क्रीडन्ति मम व्याकरणपाठ्यक्रमे चत्वारि पुस्तकानि सन्ति समीचीनं पूजे चत्वारः वेदाः सन्ति चत्वारः वेदाः सन्ति चतस्रः महिलाः वार्तालापं कुर्वन्ति चतस्रः महिलाः वार्तालापं कुर्वन्ति ब्रह्मदेवस्य चत्वारि मुखानि सन्ति ब्रह्मदेवस्य चत्वारि मुखानि सन्ति उत्तमं मनस्विते चत्वारः तालाः सन्ति चत्वारः तालाः सन्ति मम स्यूते चतस्रः कुञ्चिकाः सन्ति मम स्यूते चतस्रः कुञ्चिकाः सन्ति मम गृहे चत्वारि द्वाराणि सन्ति मम गृहे चत्वारि द्वाराणि सन्ति उत्तमम् उपविशतु वागधीश्वरी मार्गे चत्वारः आपणाः सन्ति मार्गे चत्वारः आपणाः सन्ति एकस्मिन् आपणे चतस्रः महिलाः सन्ति एकस्मिन् आपणे चतस्रः महिलाः सन्ति ताः चत्वारि वस्तूनि क्रीणन्ति ताः चत्वारि वस्तूनि क्रीणन्ति समीचीनम् उपविशतु धनलक्ष्मी मम स्यूते चतस्रः लेखन्यः सन्ति मम स्यूते चतस्रः लेखन्यः सन्ति अहं चत्वारि पुष्पाणि स्वीकरोमि अहं चत्वारि पुष्पाणि स्वीकरोमि उत्तमं दीपे क्रीडाङ्गणे चत्वारः कुकुराः गच्छन्ति क्रीडाङ्गणे चत्वारः कुकुराः गच्छन्ति क्रीडाङ्गणे चतस्रः बालिकाः क्रीडन्ति क्रीडाङ्गणे चतस्रः बालिकाः क्रीडन्ति क्रीडाङ्गणे चत्वारि कन्दुकानि सन्ति क्रीडाङ्गणे चत्वारि कन्दुकानि सन्ति समीचीनम् एकः एका एकम् एकः एका एकम् द्वयं द्वयं द्वयम् द्वयं द्वयं द्वयम् त्रयः तिस्रः त्रीणि त्रयः तिस्रः त्रीणि चत्वारः चतस्रः
चत्वारि चत्वारः चतस्रः चत्वारि एकः एका एकम् एकः एका एकम् द्वयम् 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 त्रयः तिस्रः त्रीणि त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि चत्वारः चतस्रः चत्वारि एकः एका एकम् द्वयम् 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 त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि पञ्च बालकाः पठन्ति पञ्च बालिकाः पठन्ति पञ्च वाहनानि आगच्छन्ति दश बालकाः लिखन्ति दश महिलाः खादन्ति दश विमानयानानि पतन्ति विंशतिः वाहनानि आगच्छन्ति विंशतिः छात्राः क्रीडन्ति विंशतिः बालिकाः वदन्ति पञ्च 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 षट् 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 सप्त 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 पञ्च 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 षट् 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 सप्त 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 दश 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 बालकाः दश बालिकाः दश पुस्तकानि दश बालकाः दश बालिकाः दश पुस्तकानि पञ्च चमसाः पञ्च मापिकाः पञ्च पुष्पाणि पञ्च चमसाः पञ्च मापिकाः पञ्च पुष्पाणि సమీచీనం. నేర్చుకున్నారు కదా, సంస్కృతంలో నలుగురు పురుషులను సంబోధించేటప్పుడు చత్వారహ అని పలకాలి, అదే స్త్రీలైతే చతస్రహ అని అనాలని గుర్తుంచుకోవాలి. సర్వే భవంతు సుఖినః, సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు, సర్వే భద్రాణి పశ్యంతు, మా కశ్చిద్ దుఃఖభాగ్ భవేత్, మా కశ్చిద్ దుఃఖభాగ్ భవేత్. ఓం శాంతి శాంతి శాంతిః. ఓం శాంతి శాంతి శాంతిః. జనార్దనః పఠతి విద్యాలయం గచ్చతి. జనార్దనః పఠనార్థం విద్యాలయం గచ్చతి. జనార్దనః పఠనార్థం విద్యాలయం గచ్చతి. ఉదయనః భగవద్గీతాం పఠతి. ఉదయనః జ్ఞానార్థం భగవద్గీతాం పఠతి. ఉదయనః జ్ఞానార్థం భగవద్గీతాం పఠతి. ధర్మభాషా సంస్కృతం, ధర్మభాషా సంస్కృతం.